इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः एकादशवादने आकाशवाणीतः स्वीये मन की बात इत्यस्मिन् कार्यक्रमे देशवासिभिः साकं विचार विनिमयं करिष्यति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः ह्यः द्विदिवसीय आधिकारिक यात्रार्थं मालदीवं सम्प्राप्तवान्। अपि च प्रशासनं प्रधानमन्त्री निर्धन कल्याण अन्न योजनायाः अवधिं षण्मासं यावत् अतोऽपि अवर्धयत्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थयन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः एकादशवादने आकाशवाणीतः स्वीये मन की बात इत्यस्मिन् कार्यक्रमे देशवासिभिः साकं विचार विनिमयं करिष्यति। अस्य कार्यक्रमस्य इदं 87वां संस्करणं भविता। अस्य कार्यक्रमस्य प्रसारणं आकाशवाण्याः दूरदर्शनस्य च सर्वाभिः वाहिनीभिः प्रसारयिष्यते। अपि च आकाशवाण्याः वेबफलके www.newsonair इत्यत्रापि द्रष्टुं शक्यते। अयं कार्यक्रमः आकाशवाणी, दूरदर्शनं, प्रधानमन्त्री कार्यालयः, सूचना प्रसारण मन्त्रालयः इत्येतेषां यूट्यूब वाहिनीष्वपि द्रष्टुं शक्यते। प्रधानमन्त्रिणः सम्बोधनानन्तरं अनुक्षणम् अयं मन की बात कार्यक्रमः क्षेत्रीय भाषाष्वपि श्रोतुं शक्यते। क्षेत्रीय भाषाष् अस्य पुनः प्रसारणं रात्रौ 8 भविता। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः मालदीव श्रीलंका देशयोः 5-दिवसीय यात्रारतो वर्तते। यात्रायाः प्रथमे चरणे डॉ जयशंकरः ह्यः मालदीवं सम्प्राप्तवान्। तत्रत्य विदेशमन्त्री अब्दुल्ला शाहिदः डॉ जयशंकरस्य स्वागतं कृतवान्। यात्रायाः द्वितीये चरणे विदेशमन्त्री डॉ जयशंकरः अस्य मासस्य 28 दिनांके श्रीलंकादेशस्य 3-दिवसीय यात्रायां भविष्यति। असौ अस्य मासस्य 29 दिनांके कोलम्बो नगरे आयोजयिष्यमाणे बिम्स्टेक मन्त्रिस्तरीयोपवेशने भागं स्वीकरिष्यति। प्रशासनं प्रधानमन्त्री निर्धन कल्याण अन्न योजनायाः अवधिं षण्मासं यावत् अतोऽपि अवर्धयत। अधुना अस्य वर्षस्य सितम्बर मासं यावत् लाभार्थिभ्यः अस्याः योजनान्तर्गतं साहाय्यम् अवाप्स्यति। इयं घोषणा कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् देशस्य 80 कोटितोप्यधिकेभ्यः जनेभ्यः पूर्वदेव अस्याः योजनायाः लाभः भविष्यति। सः उक्तवान् यत् देशस्य शक्तिः देशस्य प्रत्येकस्मिन् नागरिके विहिता वर्तते। प्रधानमन्त्री उक्तवान् यत् इमां शक्तिम् अतोऽपि सुदृढीकर्तुं प्रशासनम् अस्याः योजनायाः अवधिम् अवर्धयत। योजनायाः 5वं चरणम् अस्य मासान्तं यावत् समाप्तिम् एति, किन्तु प्रशासनम् योजनाम् इमाम् अवर्धयत्। प्रशासनं साम्प्रतं यावत् अस्यां योजनायां 60,2,00,000,00,000 रूप्यकाणि व्ययीकृतवत्। अपि च अस्य वर्षस्य सितम्बर मासान्तं यावत् 80,00,000,00,000 रूप्यकाणाम् अतिरिक्त व्ययः भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अस्य मासस्य 30 दिनांके दृश्य श्रव्य परान्तर्जालीय माध्यमेन 5वें बिम्स्टेक शिखर सम्मेलने भागं ग्रहीष्यति। बिम्स्टेक इत्यस्य प्रवर्तमानः अध्यक्षः श्रीलंकादेशः अस्य शिखर सम्मेलनस्य अध्यक्षतां करिष्यति। अवधेयास्पदम् अस्ति यत् बिम्स्टेक इति आर्थिक सहयोगस्य एकं क्षेत्रीय संघटनमस्ति। अस्य समूहस्य स्थापना 1997 वर्षे जाता। इति वार्ताः।